ஹாய் ஆல், நான் கமலேஸ்வரி. கோவை புவனேஸ்வரி மேம் கிட்ட நான் ஸ்ரீமன் நாராயணியும் கத்திட்டுருக்கேன். அவங்களுக்கு என் குருஜிக்கு வணக்கங்கள். கிருஷ்ண பகவானுக்கு நமஸ்காரம். நான் 10, 11, 12 தசகங்கள் கூறப்போகிறேன். தசகம் 10, சிருஷ்டி பேதனை. ராகம் மோட்சாப்தி ராகம். வைகுண்டவர்த்தித பலோத பவத் பிரசாதாத் அம்போஜயோ நிரஸ்ருஜத் கில ஜீவதேகான் ஸ்தாஸ்னூனி பூருகமயானி ததாதிரச்சாம் ஜாதிர்மனுஷ்ய நிவகான விதேவ பேதான் மித்யாத்ரகாஸ்மி மதிராக விகோபபீதிः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उत्तामदामसपदार्थविधाननुः देने त्वदीयशरणस्मरणं विभूत्यै तावत् ससज्ज मनसा सनगं सनन्तं भूयः सनातनमुनिं सनत्कुमारम् दे सृष्टिकर्मणि दुदेन नियुष्यमाणः त्वत्पादभक्तिरसिका जगृहूर्णवाणीं तावत् प्रकोपमुदितं प्रतिरुन्ददोस्य भ्रूमत्यदो जनिमृडो भवतेकदेशः नामानि मे गुरुपदानि सखा विरिञ्चेति आतौ रुरोध किल देन सरुप्रणामा एकादशाग्वयदाय विभिन्नरूपं रुद्रं विधाय दयिता वनिता सदत्वा धावन्त्यदत्त सबदानि भवत्प्रणुन्नो प्राह प्रजाविरचनाय ससादरं तं रुद्राभिसृष्टभयदाकृतिरुद्रसङ्क सम्पूर्यमाणभुवनत्रयभीदचेता मामा प्रजासृजदवत्सरमङ्गलायेति आसष्टदं कमलभूर्भवधिरीदात्मा दस्यादसर्गरसिकस्य मरीचिरत्स्कु तत्राङ्गिरा क्रतुमुनिपुलकपुलस्य अङ्गादजायद भृगुच्च वसिष्ठदच्छौ श्रीनारदः स भगवान् भवदङ्घ्रिदासः धर्मादिगान् अभिसृजन्नदः कर्तमं च वाणीं विधाय विधिरङ्गसङ्कुलोऽभूत् त्वत्पोदितैः सनकदच्च मुखैस्तनुजै उद्बोधितः स विररामदमो विमुञ्चन् वेदान् पुराणनिवहानभि सर्वविद्या कुर्वन्निजाननगना चतुराननोऽसौ पुत्रेषु देषु विनीताय ससर्गवृत्ति अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमदते हमजो विवश्य स्त्रीपुंसभावमभजन्मनुदत्वदूप्यां दाप्यां च मानुषकुलानि विवर्तयं स्वं गोविन्दमारुतपुरादिवरुन्धिरोहान्। श्रीहरिये नमः। नारायण अखिल गुरु भगवान् नमस्ते। सर्वत्र गोविन्द नाम संकीर्तनं கோவிந்தா கோவிந்தா. தசகம் 11, சனகாதியர்களுக்கு மோட்சம். மோட்சாப்தி ராகம். கிரமேண சர்க்கே பரிவர்த்தமானே கதாபீத வியாசனகாதயஸ்தே பவத்விலோகாய வைகுண்டலோகம் பிரபேதிரே மாருதமந்திரே ச மனோஜனை ஸ்ரேயச காணநாத்யை அநேகவாபி மணிமந்திரை ச. अनोपमं तं भवतो निकेतं मुनीश्वरा प्राहुरधीरगच्छा भवद्पितृचून् भवनं दिवसून् त्वास्तौ जयस्तान् विजयोऽप्यरुन्ताम्। देसां च चित्ते पदमाबगोभ सर्वं भवत्प्रेरणयैव भूमन्। वैकुण्ठलोकानुचितप्रतिष्ठौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रसप्तौ भवताश्रयतौ हरिस्मृतिर्नोऽस्तु विधिनेमतुस्तान्। तदेतदाज्ञाय भवानवप्ता सहैव लक्ष्म्या बहिरम्बुजाच्च खर्गेश्वरां सार्पितसारुबाहु आनन्दयं स्थानविराममूर्त्या प्रासाद्य कीर्तिस्तुवतो मुनीन्द्रान् अनन्यनादावदपार्षदौ तौ सम्प्रम्पयोगेन भवैस्त्रिभिर्मा मुपेदमित्यात कृपं न्यकाति त्वदीयभृत्यावदकस्य भातौ सुरारिविराउदितौ तितौ त्वौ सन्त्यासमुत्पादनकष्टश्रेष्ठौ यमौ च लोकस्य यमाभिमान्यौ। हिरण्यपूर्वककशिपुकिलैकः परो हिरण्याच इति प्रतीतः उभौ भवन्नादमशेषलोकं दृशान्यरुन्तां निजवासनान्तौ तयोर्हिरण्याच महासुरेन्द्र रणाय तावन् अनवाप्तवैरी भवत्प्रियां स्मां सलिले निमज्य चचारकर्वात् विनदन् कथावान् तवान्। ततो जले सात् शत्रुसम्भवन्तं निशम्य पप्रामकवेशं त्वां भक्तैकदृश्य शत्रुबानिधे त्वं निरुत्तिरोगान् मरुदालये स। श्रीहरिये नमः। नारायण अखिल गुरु भगवन् नमस्ते। सर्वत्र गोविन्द नाम சங்கீர்த்தனம் கோவிந்தா கோவிந்தா. தசகம் 12 வராக அவதாரம் மோட்சாப்தி ராகம். स्वायम्भुवो मनुरथो जनर्सर्कशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमाभचरणं भवदङ्घ्रिसेवा दुष्टाशयं मुनिजनैः सह सत्यलोके। कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्नानं सरोजभव कल्पयत प्रजानाम् इत्येव मे सगदितो मनुना स्वयम्भूः अम्बोरुहा च तव पादयुगं व्यसन्ति। हा हा विभो जलमहं न्यपिबं पुरस्तात् अत्याभिमज्जति मही किमहं करोमि। इत्थं त्वदङ्गरियुगलं शरणं कदोस्य नासापुडात् समभवसि कोलरूपी अङ्गुष्ठमात्रवपुरत् अदितपुरस्तात् भूयोदकुम्भि शत्रुसमजृम्भदास्त्वम् अप्रेतताविदं युदिच्य भवन्तमुच्चैर्हि विस्मेरदां विधिरगात् सहसोऽनुभिस्वै कोसावसिन्त्य महिमा किडिरित्तिदो मे नासापुडात् किमु भवेदस्थितस्य माया। इत्थं विचिन्त्यतीतादरिशैलमात्रः सत्यो भवन् किल जगर्जितघोरघोरम्। तां ते निदामुपकर्णजनस्तवस्ताः सत्यस्थितास्य मुनयो नुनुहुर्भवन्तम् तस्तोत्रहर्षुलमना परिणत्य भूयस्तोयासयं विपुलमूर्तिरवादरस्त्वम्। ऊर्ध्वप्रसारि परिधूम्रविदूधरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरकोणः दूर्णप्रदीर्णजलदः परिकूरदक्षिणा स्तोतृन्मुनीन् सिसरयन्नवधेरिदत्वम् अन्तर्जलं ततनु सङ्कुलनक्रचक्रं प्राम्यतिमिङ्गिलकुलं खलु सोर्मिमालम् आविश्य भीषणरवेण रसादलस्तान् आगम्भयन् वसुमगधि मगवेशयस्त्वं दृष्ट्वा दैत्यकदकेन रसादलान्ते संवेशितां झटिति कूढकिडिर्विभो त्वम् आपादुकानविगणय्य सुरारिकेडान् दंश्राङ्गुरेण वसुधां मदातसलीलम् अप्युत्तरन्नततरां दशनाक्रलग्न मुस्ताङ्गुराङ्गिदैवादिकविवरात्मा पुत्रदूतघोरसलिलाञ्जलेतरुदञ्जन् क्रीडावराघवपुरीश्वर भागिरोगात्। शिवनागमूर्ति की जय। सर्वत्र गोविंद नाम संकीर्तனம் கோவிந்தா கோவிந்தா. எனக்கு வாய்ப்பு கொடுத்த புவனேஸ்வரி மேம்க்கு நன்றிகள் பல. அதையும் கற்றுக்க நான் ரொம்ப ஆவலோடு இருக்கேன். நன்றி. சரி.